पुण्डरीकाक्षाय पुण्डरीकाक्षाय नमः। गोविन्देति सदा स्मरणं गोविन्देति सदा जपं सदा गोविन्द संकीर्तनं सदा गोविन्द नामस्मरणं ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద। ఓం అథ సంకల్పః। ఓం ఆచమ్య ప్రాణాచమ్యః आचम्य प्राणाचम्यः नेत्राचमनं कृत्वा ओम केशवाय स्वाहा ओम नारायणाय स्वाहा ओम माधवाय स्वाहा ओम गोविन्दाय नमः ओम विष्णवे नमः ओम मधुसूदनाय नमः ओम त्रिविक्रमाय नमः ओम वामनाय नमः ओम श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः रामोदराय नमः संकर्षणाय नमः श्रीहरे नमः श्रीकृष्णाय नमः श्रीकृष्ण परब्रह्मणे नमो नमः। देवीं वाचमजयन्त देवास्तां विश्वरूप पशुभो वदन्ति स्थानों श्रेष्ठमोर्जान्धवना धेनुर्भागान् प्रतिष्ठितो यस्यभो नाम रूपहत्यां या देवी सर्वमङ्गलं तयोस्मरणात् पुंसां सर्वतो जयमङ्गलम्। ओम आचम्य प्राणाचम्यः नेत्राचमनं कृत्वा अथ प्राणायामे विनियोगः। ओम भू ओम भुवः ओम सुवः ओम महा ओम जनः ओम तपः ओम सत्यं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। आपोषोतिरसोऽमृतं ब्रह्मभूर्भुवस्वरं हस्तं प्रक्षाल्य ओम ओम नमो उपात समस्त दुर्दक्षयद्भार श्री परमेश्वरमुद्दिश्य श्री परमेश्वर प्रीत्यर्थं शुभाभ्यां शुभे शोभने मंगल मुहूर्ते श्री महाविष्णुहोराज्ञया प्रवर्तमानस्य अद्य ब्राह्मणः द्वितीयपादार्थे श्री श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे शम्भोद्वीपे भरतवर्षे भरतखण्डे मेरोपदक्षिणदिग्भागे श्रीशैलस्य वायव्यप्रदेशे नद्यो गंगा गोदावर्यो मध्यप्रदेशे समस्त ब्राह्मण हरिहर गुरुचरण सन्निधौ अस्मिन् वर्तमान व्यवहारिक चांद्रमानेन प्रभवादि षष्ठ संवत्सराणां स्वस्य श्री क्रोधी नाम संवत्सरे आश्वयुज मासे शरदृतवे शुक्लपक्षे दशम्यां तृतीयां शुभ नक्षत्रे शुभ योगे शुभ करणे एवं गुणग्रह विशेषण विशिष्टायां शुभ तिथौ श्रीमान् श्रीमदः अडुकुल्ल गोत्रोद्भवस्य कंदी श्रीनिवास रेड्डी नामधेयस्य साई मोहन नामधेयस्य हरिका रेड्डी नामधेयस्य ईशान नामधेयस्य कंदी किष्टारेड्डी नामधेयस्य अनसूया नामधेयस्य राकेश रेड्डी नामधेयस्य संजना नामधेयस्य निहन्या नामधेयस्य मम सहकुटुम्बानां क्षेमस्थैर्यधैर्य विजयवीर्य अभय आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाम्य मोक्ष चतुर्विध पुरुषार्थ बल सिद्ध्यर्थं भक्ति ज्ञान वैराग्य योग्यता सिद्ध्यर्थं श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी श्री चंडिकावर देवता श्री दुर्गांबिका देवता करुणा कटाक्ष फल सिद्ध्यर्थं श्री विजयदशमी तृतीया श्री वाहन पूजनेन अथ आलय पूजनेन करिष्ये। ओम अर्चद प्रार्चद प्रियमेधासो अर्चद अर्चन्तु पुत्रका उदप्रवन्न दुष्टवा अर्चदः। మనసులో ఒకసారి గణపతిని ఆవాహన చేసుకోండి స్మరించుకోండి। ఓం శ్రీమన్మహాగణాధిపతిగే నమః గణానాం గణపతిం భవామహే కవిం కవీనా ఉపవస్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదాః శృణ్వన్నోతిభిసేద సాధనం సుముఖచ్ఛయేకదంతచ్చ కపిలోకర్ణికా లంబోదరచ్చ వికటా విఘ్ననాశో గణాధిపా धूमकेतुगणाध्यक्ष बालचंद्रो गजानन वक्रतुंडाय शुभकर्णा हेरंबो स्कंध पूर्वज एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ते प्रचोदयात्। श्रीमन्महागणाधिपतये नमः। आवाहनामि आवाहयाते अक्षरान् समर्पयामि। यशिवो नाम रूपाभ्यां या देवी सर्वमङ्गलः तयो संस्मरणान् पुंसा सर्वतो जयमङ्गलम्। कात्यायनाय विद्महे कन्याकुमारी च धीमहि तन्नो दुर्गे प्रचोदयात्। पटेऽस्मिन् श्री दुर्गाम्बिकायै नमः। आवाहयामि स्थापयामि पूजयामि। सनः परिषदति दुर्गाणि विश्वानावेव सिन्धुं दुरिताग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्माफलेषु जुष्टां दुर्गां देविकं शरणमहं प्रपद्ये सुतरसे तरसे नमः। अग्ने त्वं वारयानव्यो अस्मान् स्वस्ति विरति दुर्गाणि विश्वः पूच्छा पृथिवी बहुलानपूर्वी भवातो गातनयागिशम्भ्यो विश्वानिनो दुर्गः जातभेदो सिन्धुं नवादुरितवर्षिः अग्ने अत्रिवन्मासं बृहणोऽस्माकं भोजपितः तनूनां पुत्राणां च तवं सह मानमुग्रमग्निगं रवेम नमस्तदस्तात्
स्तनः परिषदति दुर्गाणि विश्वक्षामद्धेवो अतिदुरितग्निः प्रत्योषिकविद्यो अध्वरे सुतनच्च होता नव्याशदस्तिः स्वां चाग्नेतनवं विप्रयासोभा घामायजस्वः गोभीर्जुष्टमयिषो निषिक्तं तवेन्द्र विष्णोनु सञ्चरेमः नागस्य विष्णुमभि संवसानो वैष्णवी लोकम् इहमादयन्तं कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् ओम महादेवी च विद्महे सर्वशक्ति च धीमहि तन्नो देवी प्रचोदयात् यो वेदादो स्वर प्रोक्तो यो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परस्य महेश्वरः खड्गं चक्रगदेषु चापपरिघान् शूलं भुषण्डीं शिरा शङ्खं सन्ददतीं करैश्चनयनां सर्वाङ्गभूषावृतम् नीलाश्मद्योतिमास्य पाददशकां सेवे महाकालिकां यामास्तौत्वविदो हरौ कमलजो हुन्तं मधुकैटभम् अक्षस्राक्पारशो गदेषु गुरिशं पद्मं दर्भकुण्डिकां दण्डं शक्तिमसिं च चर्मजलजां घण्टां सुरभाजनम् ओम श्री महागणाधिपतये नमः श्री दुर्गांबिका देवताभ्यो नमः अथ विजयदशमी तिथियां शुभ नक्षत्रे शुभ योगे ओम नवानां ग्रहाणाम् अत्यंत आनुकूल्यता फल सिद्धिरस्तु तथास्तु। पशुमान् भवति आपो भैरायतनं भेद आयतनवान् भवति अथ पुष्पैश्च पूजयामि अतलकङ्कणधारणवृत्तयित्वा ॐ राजा बलिभद्रा कङ्कणधारणसिद्धये ॐ धूर्वसि धूर्वारोहन्त पुष्पिणैः ओम यो वेदादो स्वर प्रोक्तो यो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परस्य महेश्वरः शतमानं भवति शताय पुरुषदेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति पुष्पिणी बृहस्पति प्रसूतास्तनो मुञ्चत्वं सिद्धये